नमस्कार मित्राणि शुभसन्ध्या। बहूनां तत्र एव आवेदनम् आसीत् निवेदनम् आसीत् यत् व्याकरणसम्पर्कीय किमपि वीडियो आनयन्तु इति। अतः सत्रेस्मिन् वयं चर्चां कुर्मः 2016 तः प्रारभ्य 2021 पर्यन्तं ये प्रश्नाः OSST इति मध्ये व्याकरणगतप्रश्नाः आसन् तेषां सम्पर्के चर्चां कुर्मः। प्रश्नपत्रस्य सम्पूर्णं विश्लेषणं कुर्मः। प्रत्येकप्रश्नस्य समीचीनम् उत्तरं किमस्ति, पुनश्च तादृशः के विकल्पाः सन्ति भवितुम् अर्हन्ति एतस्मिन् विषये अपि चर्चां कुर्मः एव। प्रारम्भं कुर्मः एव वयं सम्प्रति। प्रथममेव अस्ति प्रत्यहं प्रयासं करोमि व्याकरणसम्पर्कीय एकमेकं वीडियो आनेतुम् एव। प्रारम्भं कुर्मः एव। ततः पूर्वम् एकं प्रश्नम् अहं तत्र उक्तवान् आसं। संस्कृतभाषायां वर्णमालानां 64 भवति, केचन उक्तवन्तः 64, पुनश्च केचन उक्तवन्तः 52, भिन्नभिन्नमतमेव सर्वे स्थापितवन्तः। तदर्थम् एकमेव अत्र उपस्थापयामि भवतां पुरस्तात् एव। पश्यन्तु, संस्कृतवर्णमालायां भिन्नभिन्न मतान् दृष्ट्या एव तत्र उत्तराणि अपि भिन्नं भिन्नं भवन्ति। यथा लघुसिद्धान्तकौमुदीं यदि पश्यन्ति चेत् तत्र लघुसिद्धान्तकौमुदीमध्ये 42 इति एव भवन्ति एव, किन्तु पाणिनीयग्रन्थानुसारं 63 अथवा 64 भवति। पुनश्च माहेश्वरसूत्रानुगुणं पश्यामः चेत् अपि 42 भवति। अतः यद् अस्माकम् उत्कलीयपुस्तकमपि अस्ति NCERT मध्ये अपि 42 इत्येव लिखितम् अस्ति। अतः एतदेव अस्माकं ग्रहणयोग्यः। भिन्नभिन्नसमये वयं तमपि स्थानानुगुणं तस्य उत्तरं भिन्नरूपेण लिखितुं शक्नुमः, किन्तु CHT पुनश्च OSSTT मध्ये भवन्तः यदि नाम परीक्षायां यदि लिखन्ति चेत् तत्र एव 42 एव लिखन्तु चेत् सम्यक् भवन्ति एव। अत्रापि 40, 50 इत्यपि वदन्तः सन्ति केचन। जनानां भिन्नं भिन्नं मतम् अस्ति, किन्तु सर्वयोग्यः भवति 42 इति। 42 एव स्थापनीयं चेत् सम्यक् एव। अस्तु, सम्प्रति व्याकरणसम्पर्के आसीत्, अतः व्याकरणसम्पर्के एव सामान्यं चर्चां कारितवान्। सम्प्रति प्रश्नस्य आरम्भं कुर्मः। मूल्याङ्कनं पश्यन्तु। व्याकरणे व्याकरणभागे के विभागाः सन्ति, पुनश्च कस्मात् विभागात् कति अङ्काः आगच्छन्ति पश्यन्तु। आहत्य अङ्कानां संख्या यदि गणनां कुर्मः चेत् टोटल् भवति 10 अङ्कानामेव प्रश्नः आगच्छति एव। तत्र स्त्रीप्रत्ययात् अङ्कद्वयं भवति। प्रकृतिप्रत्ययात् यदि पश्यामः चेत् तत्रापि अङ्कद्वयं भवति। कारकविभक्तिसन्दर्भात् अपि प्रश्नद्वयं। णत्वविधिसत्त्वविधिसन्दर्भात् प्रश्नद्वयम्। इदानीम् अष्टावत् एव। शब्दरूप पुनश्च विशेषणविशेषात् अपि एतस्मात् अपि अङ्कद्वयम् आहत्य 10 अङ्कान् एवं प्रकारेण भवन्ति एव। प्रारम्भं कुर्मः। प्रारम्भिकसमये प्रत्येकवर्षस्य प्रश्नवस्तुरस्य मूल्याङ्कनं कुर्मः। पश्यन्तु, अत्र विशेष्य विशेषणसम्पर्कात् एव प्रश्नः अस्ति। शुद्धं वाक्यं चिनोतु। माता पूज्याः, मातरः पूज्या, माता पूज्या, मातरः पूज्य। समीचीनम् उत्तरं यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति माता पूज्या इति। किमर्थं? पश्यन्तु, माता पूज्या, माता एकवचने अस्ति, पूज्या अपि एकवचने एव अस्ति। अन्यत्र मातः पूज्याः एकवचने, पुनश्च एतद् बहुवचने अस्ति। मातरः पूज्या एतद् बहुवचने अस्ति, एतद् एकवचने अस्ति। मातरः पूज्य इति न भवति, यतोहि मातरः पूज्या इति करणीयं, यदि पूज्यः पुल्लिङ्गः भवति। अस्तु, अतः सम्यक् उत्तरं ज्ञातवन्तः एव। माता पूज्या इति भवति। तथैव भिन्नभिन्नप्रश्नः भवितुम् अर्हन्ति एव। पिता पूज्यः इति भवितुम् अर्हति एव। देवाः पूज्यः इति भवितुम् अर्हन्ति एव। अतः एवं प्रकारेण प्रश्नः भवति चेत् तत्र किञ्चित् अस्माकं ध्यानं दातव्यम् अस्ति। विशेष्यं विशेषणविषये किञ्चित् विशेषरूपेण ध्यानं दातव्यम् एव। परवर्ती प्रश्नः पश्यन्तु। णत्वविधिसन्दर्भात् एव अस्ति। णत्वविधि प्रारम्भिकसमये उक्तवान्। णत्वविधिसन्दर्भात् एव अयं प्रश्नः वर्तते। शुद्धं पदं चिनोतु। अपराह्नः, अपराह्नः, अपराह्नम्, अपराह्नानि। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। समीचीनविकल्पः अत्र किं भवति? शुद्धं पदं चिनोतु। णत्वविधिं जानन्ति एव। यदि रु र श एतैः वर्णत्रयम् अस्ति, रु र श एतयोः एतेषां परवर्तिसमये यदि किं भवति, यदि नकार आगच्छति तर्हि नकारस्य किं भवति? णकारे परिवर्तनं भवति। अतः अपराह्नः सर्वत्र पश्यन्तु नकारस्य एव प्रयोगः अस्ति। अतः अत्र सम्यक् विकल्पः भवति अपराह्नः इति। अपराह्नः सम्यक् विकल्पः बि एव भवति। परवर्ती प्रश्नः पश्यन्तु। अशुद्धं पदं चिनोतु। सत्त्वविधिसन्दर्भात् एव अस्ति। सत्त्वविधि यदि क्षणमेकं सत्त्वविधिसन्दर्भात् एव प्रश्नः भवति एव। अशुद्धं पदं किं पदम् अशुद्धम् एवं प्रकारेण प्रश्नमस्ति एव। धूलिसात्, आत्मसात्, अग्निसात्, भस्मसात्। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव।
2019 तमे प्रश्न आसीत् धूलिसात् आत्मसात् अग्निसात् भस्मसात्। अत्र समुचितविकल्पः भवति भस्मसात् इति एव। परवर्ती प्रश्न पश्यन्तु। दुष्टः शिष्टं कुध्यति रेखाङ्कितपदस्थाने शुद्धं पदं चिनोतु। रेखाङ्कित अत्र कुत्र अस्ति? शिष्ट इति स्थाने रेखा आसीत् एव, अहम् इदानीम् अस्ति। दुष्टः शिष्टं कुध्यति रेखाङ्कितपदस्थाने शुद्धपदं चिनोतु। शिष्टेन शिष्ठेण शिष्ठाय शिष्टात्। अत्र एकं सूत्रमस्ति, क्रुध्यति दुः क्रुद् इत्यादि स्थाने चतुर्थी व्यक्ति प्रयोगः भवति। दुः क्रुद् अस्ति चेत् तत्र चतुर्थी व्यक्तिः प्रयोगः भवति एव। अतः अत्र समुचितविकल्पः भवति शिष्टायः। दुष्टः शिष्टाय कुध्यति, सम्यक् विकल्पः दुष्टः शिष्टाय क्रुध्यति, सम्यक् विकल्पः ऑप्शन बी एव भवति, ऑप्शन सी, क्षम्यताम्, ऑप्शन सी एव अत्र सम्यक् विकल्पः भवति। परवर्ती प्रश्नं पश्यन्तु। पितृशब्दस्य द्वितीया बहुवचने किं रूपं भवति? पितरः पितॄन् पितॄन् पितॄणां। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सर्वदा प्रश्नकर्तारः किं कुर्वन्ति? हलन्त पुनश्च डबल रू मध्ये प्रभेदम् अधिकाधिकं दर्शयन्ति। अतः सम्यक् विकल्पः अत्र किं भवति एकवारं भवन्तः वक्तुम् अर्हन्ति। पितृशब्दस्य द्वितीया बहुवचने किं रूपं भवति? सम्यक् उत्तरम् अत्र भवति पितॄन् इति। पितॄन् एव अत्र सम्यक् विकल्पः भवति, हलन्त भवति एव तत्र। परवर्ती प्रश्नः अस्ति। तिङन्तपदं नाम किं? क्रियापदं, समस्तपदं, कृदन्तपदं, तद्धितपदं। पश्यन्तु, तिङन्तपदं सन्धिं कुर्वन्तु, ति अन्तः इति भवति। अत्र तिङन्त इत्युक्ते ति अन्तः तिङन्तः, एवं प्रकारेण तस्य अर्थः समागच्छति। तिङन्त इति शब्दस्य अर्थं किमस्ति? ति इति अन्ते यदि भवति, ति यदि अन्ते भवति चेत् तत्र किं भवति? तिङन्त इति भवति। कुत्र भवति? अत्र समीचितविकल्पः भवति क्रियापदे। यथा पश्यन्तु, उदाहरणम् एकं स्थापयामि। गच्छति, अत्र ति एव आगच्छति, अत्र सम्यक् उत्तरं भवति क्रियापदं। तिप्तस्जि इति वदामः खलु, पठति गच्छति, अत्र ति इति आगच्छति, अतः सम्यक् विकल्पः अत्र तिङन्त इति भवति। तिङन्त नाम क्रियापदम् इति वक्तुं पारयामः। तिङन्तपदानि के सन्ति? क्रियापदानि। परवर्ती प्रश्नः अस्ति। घायप्रत्ययान्तः शब्दः कः? मुक्तिः, गत्वा, पठनं, रोगः। प्रायः जानन्ति एव अत्र सम्यक् विकल्पः रोगः भविष्यति इति। तथापि एकवारम् अन्येषां विषये सामान्यरूपेण चर्चां कारयामि। मुक्तिः, अत्र 3 प्रत्ययस्य प्रयोगः अभवत्। मुक्तिः मध्ये 3 प्रत्ययस्य प्रयोगः अभवत् एव। तथैव परवर्तीं पश्यन्तु। पठनं, पठनमध्ये ल्यूट् प्रत्ययस्य प्रयोगः। पाठयुक्त ल्यूट् प्रत्ययस्य प्रयोगः अत्र अभवत्। पुनश्च गत्वा गमयुक्त त्वा प्रत्ययस्य। अत्र मुक्तिमध्ये 3, पठनं मध्ये ल्यूट्, गत्वा मध्ये त्वा प्रत्यय। अतः अत्र समीचीनविकल्पः स्वयमेव भवति रोगः इति। रुजुयुक्त घाय रोगः इत्येव सिद्धं जायते एव। अस्तु, परवर्ती प्रश्नं पश्यामः। पतन् इति एकं शब्दमस्ति। पतन् इति शब्दे अत्र कः प्रत्ययः भवति इति प्रश्नं करोति, अथवा एतस्य प्रकृतिं, धातु अत्र किमस्ति, प्रकृतिप्रत्ययं किमस्ति इति पृच्छति एव। पतयुक्त ल्यूट्, पतयुक्त शत्रु, पतयुक्त तवतु, पतयुक्त 3। पतयुक्त ल्यूट् किं भवति? पतनम् इति सिद्धं भवति। पतयुक्त ल्यूट् पतनम् इति एव जायते। द्वितीय पश्यन्तु। पतयुक्त तवतु पतितवत् अथवा पतितवान् इति भवति। पतितवत् नपुंसकलिङ्गे भवति, अतः सम्यक् विकल्पः अत्र भवति पतयुक्त शत्रु पतन् इति भवति। पतयुक्त 3 सम्यक् विकल्पः अत्र पतयुक्त शत्रु एव सिद्धं भवति एव। पतन् पतयुक्त शत्रु, एतस्य अपि 3 लिङ्गेषु अपि भिन्नं भवति। यथा पुल्लिङ्गे भवति पतन्, स्त्रीलिङ्गे पतन्ति दीर्घैकार आगच्छति, तथैव नपुंसकलिङ्गे पतति इति सिद्धं जायते एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती ये केपि पश्यन्ति ते एकवारमेव तत्र उत्तराणि अपि कामेण्ट् बाक्स् मध्ये अपि लिखन्तु, येन वयं ज्ञातुं पारयामः। अन्ते अपि लिखन्तु भवन्तः कियत् अङ्कान् प्राप्तवन्तः एकवारं तदपि जानीमः। अग्नि इत्यस्य स्त्रीप्रत्ययरूपम्, अग्नि इति यदस्ति तस्य स्त्रीरूपं किम् अस्ति? अग्निकन्या, अग्नि, अग्नायि, अग्निः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अग्नि इत्यस्य स्त्रीप्रत्ययरूपं किं भवति? अग्नि इति पदस्य स्त्रीपदं रूपम् अस्ति अग्नायि इति एव। अग्नायि एव एतस्य स्त्रीपदं रूपं भवति। परवर्ती प्रश्नः अस्ति उपधा। उपधा इति शब्दस्य को अर्थः? उपधा इति शब्दस्य को अर्थः? अन्त्यवर्णः, अन्त्याद् वर्णात् पूर्ववर्णः,
अथवा अन्त्यस्वरः एव अथवा आद्यस्वरः। पश्यामः चेत् अत्र समुचित उत्तरं भवति उपधा इत्युक्ते अन्त्यात् वर्णात् पूर्ववर्णः। अत्र वर्णः इति वारद्वयम् अभवत् एव, अन्त्यात् वर्णात् पूर्ववर्णः एव उपधा एव भवति अस्माकं। परवर्ती प्रश्नं पश्यन्तु। गच्छन्ति या सा का, या गच्छन्ति सा का, गच्छत्, गच्छन्, गच्छन्ति, गच्छन्तिम्। अत्र समुचितविकल्पं यदि पश्यामः चेत् अत्र समुचितविकल्पं भवति गच्छन्ति इति एव। किमर्थं? गच्छत्, गच्छन्ति या सा शत्रुप्रत्ययान्तः भवति एव। शत्रुप्रत्ययान्ते कथं भवति? प्रारम्भिकसमये गच्छत् इति मूलपदम् आगच्छति, पुल्लिङ्गे तस्य गच्छन् इति भवति, स्त्रीलिङ्गे गच्छन्ति इति एव जायते एव। अतः सम्यक् उत्तरम् अत्र भवति गच्छति या सा गच्छन्ति इत्येव सिद्धं जायते। परवर्ती प्रश्नं पश्यन्तु। परिहियुक्तकारः, पुनश्च एव सन्धिसन्दर्भात् एव प्रश्नः अस्ति। परिहियुक्तकारः, परिकारः, परिष्कारः, परिकारः, परिष्कारः। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। परिहियुक्तकारः किं भवति? अत्र सम्यक् उत्तरं परिहियुक्तकारः परिष्कारः एव भवति। सम्यक् विकल्पः अत्र परिष्कारः इति एव जायते एव। तथैव परवर्ती प्रश्नं पश्यन्तु। सन्धिः, अत्र का विधि चलति? पदविधि, वाक्यविधि, वर्णविधि, प्रत्याहारविधि। सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। सन्धिः अत्र का विधि प्रचलति एव? अत्र सम्यक् उत्तरं भवति वर्णविधि एव। यतोहि वर्णयोः मेलनं भवति। यथा राजायुक्त इव एकं शब्दमस्ति एव, राजायुक्त इव। अग्रे अपि प्रश्नः अपि अस्ति, राजैव इति भवति। अतः वर्णयोः मेलनम् अत्र भवति, अतः एकारस्य आगमनं भवति। अतः सम्यक् उत्तरम् अत्र अस्ति वर्णविधि इति। परवर्ती प्रश्नं पश्यन्तु। मृग प्लस् इन, काचित् एतत् प्रश्नं नाम प्रश्नमेव मां वाट्सप् अपि कृतवान् आसं। मृगेण इति सन्धिविच्छेदं किं भवति इति। अतः सम्यक् उत्तरं यदि पश्यामः चेत् अत्र सम्यक् उत्तरं भवति मृगेण इति। मृग प्लस् इनः मृगेण भवति। कथम्? अत्र मृगमध्ये ऋकारः अस्ति, ऋकारस्य किं भवति? अत्र ऋकारकारणात् अत्र नकारस्य णकारे परिवर्तनं भवति। तथैव अन्येषामपि भवति। रामः युक्त इन रामेण अपि सिद्धं नाम भवति। अतः तादृशः प्रश्नः अपि भवितुम् अर्हन्ति एव। मृगः प्लस् इन मृगेण इत्येव सिद्धं भवति। तथैव परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति, शब्दसन्दर्भात् एव अस्ति, पुनश्च शब्दरूपसन्दर्भात् अस्ति। पति पञ्चमी एकवचने किं रूपं जायते? पतिशब्दस्य पञ्चमी एकवचने किं रूपं भवति? प्रायः किञ्चित् भवन्तः एतत् स्मरणे स्थापयन्तु। इकारान्तशब्दात् किञ्चित् अभ्यासं कुर्वन्तु एव। बहुवारं दृष्टवान्, इकार पतिशब्दस्य बहुवारं पृच्छति। अतः पति, पितृ नाम एतस्मात् सन्दर्भात् नाम प्रश्नाः भवन्ति, तान् एकवारं पश्यन्तु चेत् सम्यक् अङ्कान् आगमिष्यति एव। पतिशब्दस्य पञ्चमी एकवचने किं भवति? सम्यक् विकल्पः अत्र भवति। पतिशब्दस्य पञ्चमी एकवचने पत्युः इति एव सिद्धिः जायते एव। पतिशब्दस्य पञ्चमी एकवचने पत्युः इति एव भवति। परवर्ती अत्र पञ्चमी मध्ये यथा अस्ति, षष्ठी मध्ये अपि तथैव अस्ति। उभयोः मध्ये परिवर्तनं नास्ति एव किमपि। परवर्ती प्रश्नं पश्यन्तु। चतुर्शब्दस्य स्त्रीलिङ्गे द्वितीयायां, चतुर्शब्दस्य स्त्रीलिङ्गस्य द्वितीया विभक्त्यां किं भवति इति प्रश्नं करोति। चतुर्शब्दः अस्ति एव, तस्य पुल्लिङ्गे भवति चत्वारः, स्त्रीलिङ्गे चतस्रः, नपुंसकलिङ्गे चत्वारि, एवं प्रकारेण तत्र रूपत्रयं भवति। अत्र स्त्रीलिङ्गे द्वितीयं किं भवति इति प्रश्नं करोति। अत्र पश्यामः चेत् समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। तत्र नपुंसकलिङ्गे चत्वारि इति भवति, पुल्लिङ्गे चत्वारः इति भवति। अतः स्त्रीलिङ्गे किमस्ति? अत्र चतस्रः इति एव सिद्धिं जायते। स्त्रीलिङ्गे चतस्रः इति एव भवति। परवर्ती प्रश्नः अस्ति। इदं नपुंसकलिङ्गे द्वितीयवचने, द्वितीयबहुवचने इदं शब्दस्य नपुंसकलिङ्गस्य द्वितीयबहुवचने किं भवति? इमान्, इमानि, इमाः, अमूनि। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। इदं शब्दं जानन्ति एव। इदं शब्दस्य नपुंसकलिङ्गस्य द्वितीयबहुवचने, इदम्, इमे, इमानि एकवचने, तथैव पुनरेकवारं तत्र आगच्छति इदम्, इमे, इमानि एव। अतः सम्यक् विकल्पः अत्र भवति इमानि इति। इमानि एव अत्र समुचितविकल्पः भवति। परवर्ती प्रश्नं पश्यन्तु। इन्द्रस्य स्त्री एकपदी कुरुतु। इन्द्रस्य स्त्री का अस्ति इति प्रश्नं करोति। इन्द्रस्य स्त्री इन्द्राणी एव सिद्धिः जायते। इन्द्रस्य स्त्री इन्द्राणी। परवर्ती प्रश्नः। तदा कर्ण, तदा कर्ण्य, अत्र सन्धिविच्छेदे किं भवति?
तत् आकर्ण्य, अत्र सम्यक् विकल्पः भवति तदाकर्ण्य तत् आकर्ण्य इति एव सिद्धं भवति एव। सन्धिसन्दर्भात् एव अस्ति, अत्यन्तः सरलः प्रश्नः, अत्र संशयः एव नास्ति कस्यचित्। पुनश्च एकवारं पश्यन्तु, पतिशब्दात् एव प्रश्नः अस्ति। 2016 तमे वर्षे प्रश्नः आसीत्, पति पञ्चमी एकवचने किं रूपं सिद्धं भवति। पूर्वमपि उक्तवान् पतिशब्दः भवति, अतः पत्युः एव अत्र शुद्धम् उत्तरम् अस्ति। सम्यक् विकल्पः एतदेव भवति एव। प्रायः प्रश्नाः 2016 मध्ये ये आसन् ते एव 2019 मध्ये पुनश्च रिपीट् एव अभवन् एव, नूतनाः न सन्ति तत्र कोऽपि। पुनश्च इदं नपुंसकलिङ्गे द्वितीयबहुवचने किं रूपं सिद्धं भवति, अत्र पूर्वमपि उक्तवान्, पुनरेकवारं वदामि, इमानि इति एव सिद्धं जायते। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति, इन्द्रस्य स्त्री का, इन्द्रस्य स्त्री का, ऐन्द्री ऐन्द्रिं शची इन्द्राणी। अत्र सम्यक् विकल्पं यदि पश्यामः चेत् इन्द्रस्य स्त्री इन्द्राणी एव भवति। बहुत्र शची अपि लिखन्ति, किन्तु अत्र इन्द्रस्य एकपदीकरणे पृच्छति, अतः इन्द्रस्य इन्द्राणी एव वक्तुं पारयामः एव। परवर्ती प्रश्नः अस्ति, चतुर्शब्दस्य स्त्रीलिङ्गे द्वितीयायां किं भवति। चत्वारि, चत्वारः, चतस्रः, चतुर्षु। सम्यक् विकल्पं यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति, चतुर्शब्दस्य स्त्रीलिङ्गे द्वितीयायाम् अत्र भवति चतस्रः इति। चतुर्शब्दस्य स्त्रीलिङ्गे द्वितीयायां चतस्रः इति एव अत्र सम्यक् विकल्पः भवति। परवर्ती प्रश्नः अस्ति, 2016 तः एव अस्ति, दशरथस्य कति पत्न्यः आसन्। त्रीणि, त्रयः, तिस्रः, त्रयम्। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। दशरथस्य कति पत्न्यः आसन् इत्युक्ते अत्र तिस्रः पत्न्यः आसन्। एकः, एका, एकं शब्दसन्दर्भात् एव अस्ति, संख्यावाचकज्ञाननिमित्तमेव प्रश्नः भवति। द्वे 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 समाने भवति। त्रयः, तिस्रः, त्रीणि, पुनश्च चतुर्मध्ये चतुरः, चत्वारः, चतस्रः, चत्वारि, अनन्तरं पञ्चतः समानरूपेण एव चलति। अत्र प्रश्नः अस्ति, दशरथस्य कति पत्न्यः आसन्, अत्र सम्यक् विकल्पः अस्ति तिस्रः इति। परवर्ती प्रश्नं पश्यन्तु, उपधा इत्यस्य कः परिभाषा कः अर्थः च। पूर्वमपि आसीत् प्रश्नः, सम्प्रति पुनरेकवारं समानप्रश्नः एव अस्ति। उपधा इत्यस्य कः परिभाषा को अर्थः। उपधा इत्यस्य परिभाषा अत्र अर्थं भवति च अन्त्यवर्णस्य पूर्ववर्तीवर्णः भवति एव उपधा। यः अन्तिमवर्णः अस्ति तस्य पूर्ववर्णः भवति एव उपधा एव। परवर्ती प्रश्नः पश्यन्तु, शुद्धं पदं चिनोतु। पुनश्च णत्वविधिसन्दर्भात् एव प्रश्नः पृच्छति अत्र, सर्वाङ्गिनः, सर्वाङ्गिणः, सर्वाङ्गिनः, सर्वाङ्गिणः। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सर्वाङ्गिनः अत्र समुचितं विकल्पं किं भवति। एतद्द्वयं तु न भविष्यति, यतोहि अत्र नकार अस्ति, अतः अन्तिमविकल्पद्वयेषु एव कश्चन भवेत्। अत्र सम्यक् विकल्पः भवति सर्वाङ्गिणः इति। परवर्ती प्रश्नं प्रति पश्यामः। परवर्ती प्रश्नः वर्तते एव, तत्र एकः एव अस्ति सर्वाङ्गिनः इति, उभयोः नास्ति, उभयत्र एव टिक् स्थानमस्ति। तदाकर्ण्यः, अत्र सन्धिविच्छेदं किं भवति, तत् आकर्ण्यः तदाकर्ण्य। पूर्वमपि आसीत्, पुनश्च समानप्रश्नः अपि अत्रापि अस्ति एव, तत् आकर्ण्यः तदाकर्ण्यः इति। परवर्ती प्रश्नं पश्यन्तु, किमर्थं पुनश्च एतदेव प्रश्नः आगतमेव। शुद्धं वाक्यं चिन्वतु। समानप्रश्नः पूर्वमपि आसीत्, इदानीं पुनश्च अस्ति। जननी पूजास्पदा, जननी पूजास्पदा, जननी पूजास्पदं, जननी पूज्यास्पदा, पुनश्च अस्ति जननी पूजास्पदा। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। जननी कीदृशी अस्ति, अत्र जननी पूज्यास्पदा एव सम्यक् विकल्पः अत्र भवति एव। परवर्ती प्रश्नं पश्यन्तु, अधोलिखितेषु कुत्र स्वाभाविकं सत्त्वविधिः भवति। भासते, षण्मास, विषमः, कृष्णः। स्वाभाविकं सत्त्वविधिमेव अस्ति एव। पश्यामः चेत् तत्र समुचितविकल्पं भवति प्रथमविकल्पद्वयमेव। भासते, षण्मास, उभयत्र एव समानः भवति, यतोहि षण्युक्तमासः षण्मासः। अत्र पूर्वमेव सत्त्वम् अस्ति, सकारस्य आदेशः एव भवति, मूलशब्दे एव। अत्र दन्त्यसतः मूर्धन्यस्य मध्ये परिवर्तनं न भवति एव। तथैव भासते मध्ये अपि तथैव भास् धातु स्वयमेव तत्र मूर्धन्यस्य एव आगमनम् अस्ति, तत्र दन्त्यस्य आवश्यकता एव नास्ति। अतः अत्र विकल्पद्वयमेव अत्र समीचीनं भवति। एकमस्ति भासते प्रारम्भिकसमये, अन्यमेकमेव षण्मास इति।
सम्प्रति परवर्ती प्रश्नं पश्यन्तु। एते प्रश्नाः 2021 तः एव अस्ति। 2021 मध्ये ये प्रश्नाः आसन् तेषां सम्प्रति मूल्याङ्कनं वयं प्रारभामहे। प्रथम प्रश्न अस्ति एव चतुर्नपुंसकलिङ्गे प्रथमायां चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमा विभक्ति किं भवति? चत्वारि तदनन्तरमेव चत्वारः चतस्रः चतुर्णां सम्यक् विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमविभक्तिमध्ये किं भवति? नपुंसकलिङ्गे इति पृच्छते अतः सम्यक् विकल्पः अत्र भवति चत्वारि इति। पुल्लिङ्गे चत्वारः स्त्रीलिङ्गे चतस्रः इत्येव सम्यक् भवति, किन्तु यतोहि अत्र नपुंसकलिङ्गे पृच्छति अतः चत्वारि एव शुद्धं भवति। परवर्ती प्रश्नः अस्ति यत् शब्दस्य स्त्रीलिङ्गे षष्ठी बहुवचने किं भवति? यत् शब्दस्य षष्ठी बहुवचने इति पृच्छति एव। यया तृतीयविभक्ति अस्ति, याभ्यां तृतीय चतुर्थी पंचमी मध्ये आगच्छति, एतत् सम्यक् उत्तरम् एतदेव भवति। यतो यस्यामेव आगच्छति सप्तमी एकवचने एव, यासामेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः एव। क्रियान्वयी किं? क्रियान्वयी किं? समासः वाक्यं पदं कारकम्। सम्यक् विकल्पः अत्र भवति एव क्रियान्वयी कारकम् इति। क्रियान्वयी कारकम्। परवर्ती प्रश्नं पश्यन्तु। पति शब्दस्य तृतीय एकवचने किं रूपं सिद्धं? पतिना, पत्या, पत्ये, पत्युः। अत्र सम्यक् विकल्पं पश्यन्ति चेत् अत्र समुचित विकल्पः भवति पति शब्दस्य तृतीय एकवचने पत्यः इति रूपं सिद्धं भवति एव। यतो पत्युः एव पंचमी षष्ठी विभक्ति मध्ये एव आगच्छति अतः अत्र समुचित विकल्पः भवति पत्याः इति, पत्या इति। परवर्ती प्रश्नं पश्यन्तु। आगम युक्त लिटि लिटि प्रथम पुरुष एकवचने किं रूपं सम्यक् भवति? आगच्छति, आगच्छेत्, आगच्छत्, आगमिष्यति। सम्यक् विकल्पः अत्र यदि पश्यामः चेत् अत्र समुचित विकल्पः अस्ति आगमिष्यति इति, समुचित विकल्पः अत्र भवति एव। तथैव परवर्ती प्रश्नं प्रति गच्छामः। दधि प्लस आनयः सन्धि निष्पन्नं रूपं किं? दधि प्लस आनयः। अत्र समुचित विकल्पः अस्ति एव दधि प्लस आनयः दध्यानयः इति। दधि प्लस आनयः दध्यानयः। इकार इको यणाचि सूत्रमस्ति खलु, इको यणाचि सूत्रानुगुणम् अत्र किं भवति? इकारात् परं यदि अकार अथवा अन्यस्वरवर्ण आगच्छति चेत् तत्र यकारस्य आदेशः भवति। अतः तदनुगुणं दधि प्लस आनयः दध्यानयः एव सिद्धं जायते। परवर्ती प्रश्नः अस्ति पुनश्च यथा पूर्वम् आसीत् मृगेण इति प्रश्नः आसीत् एव पूर्वं 2019 मध्ये मृगेण, तदनुगुणम् अत्र पुनश्च णत्वविधि सम्बन्धीय प्रश्नः वर्तते। रामयुक्त इन शब्दस्य शब्दं किं भवति? राम प्लस इन। समुचित अत्र विकल्पः अस्ति रामयुक्त इन रामेण इति। रामयुक्त इन रामेण इति शुद्धं भवति। परवर्ती प्रश्नं पश्यन्तु। परिष्कारः शुद्धं निष्पन्नं रूपं किं? परिष्कारः अत्र कः स अत्र शुद्धम् इति पृच्छति। परियुक्तकारः परिष्कारः इति एव अत्र सम्यक् विकल्पः भवति। अत्र तु उत्तरमेव उक्तवान् एव परियुक्तकारः परिष्कारः, अत्र एषः स आगच्छति मूर्धन्य स। परवर्ती प्रश्नः अस्ति पठत् पठयुक्त शत्रु सम्यक् विकल्पः किं भवति? पठत्, पठमानः, पठनं, पठितवान्। अत्र अधोतः किञ्चित् स्पष्टतां कृत्वा गच्छामि। पठितवान् अत्र तवतु प्रत्ययस्य प्रयोगः अस्ति, लिखामि एकवारं तवतु इति। पठनम् अत्र ल्यूट् प्रत्ययस्य व्यवहारः अस्ति। पठमानः अत्र शानच् प्रत्ययः अस्ति। एवं प्रकारेण सन्ति एव। परवर्ती समये पश्यन्तु पठत् इति शब्दम् अस्ति। पठत् इति शब्दस्य अत्र समुचित विकल्पः भवति पठयुक्त शत्रु पठत् इति भवति एव। पठत् नपुंसकलिङ्गे, पुल्लिङ्गे पठन्, स्त्रीलिङ्गे पठन्ति, एवं रूपेण एव चलति अस्य क्रमः एव। परवर्ती प्रश्नं पश्यन्तु। पाचकस्य स्त्रीप्रत्यये रूपं किं? पाचकशब्दः अस्ति, पाचकशब्दस्य स्त्रीरूपं किम् अस्ति? पाचकाः, पाचकं, पाचिका, पाचिकाः। पश्यामः चेत् अत्र समुचित विकल्पः भवति पाचकस्य स्त्रीलिङ्गे रूपं भवति पाचिका इति। पाचकस्य स्त्रीलिङ्गरूपम् अस्ति पाचिका। तथैव शृगालशिशुः समासः पृच्छति एव। बहुव्रीहिसमासः, कर्मधारयसमासः, द्विगुसमासः, तत्पुरुषसमासः। यदि पश्यामः चेत् अत्र समुचित विकल्पः भवति शृगालशिशु, शृगालस्य शिशु, शृगालशिशु षष्ठी तत्पुरुषः वक्तुं पारयामः एव। परवर्ती प्रश्नः अस्ति सन्धिसन्दर्भात् एव। कस्मिंश्चित् सन्धिविच्छेदं कुरुत।
कस्मिन् जुक्तचित् कस्मात् जुक्तचित् कः जुक्तचित् कयोः जुक्तचित् अत्र पश्यामः चेत् समुचितविकल्पः अत्र भवति कस्मिन् जुक्तचित् कस्मिंश्चित् कस्मिन् जुक्तचित् कस्मिंश्चित् इति भवति एव कस्माश्चित् एव भवति अत्र तकारस्य आगच्छति कः जुक्तचित् कश्चित् कयोः जुक्तचित् कयोश्चित् एवं प्रकारेण रूपं सिद्धि भवति एव पुनश्च अस्ति तेन इति शब्दः अस्ति एतस्य उत्तरं कदाचित् भिन्नं भविष्यति यतोहि अनुच्छेदात् अस्ति अतः अनुच्छेदे यत् अस्ति तदनुगुणमेव अत्र उत्तरम् आगमिष्यति अतः एतं त्यजामः एव अग्रे गच्छामः राजेव सन्धिविच्छेदं कुरुत राजेव शब्दस्य सन्धिविच्छेदं करोतु राजन् जुक्त इव राजा जुक्त इव राज्ञा जुक्त इव राज्ञी जुक्त इव अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति राजा जुक्त इव राजैव इत्युक्ते अकारात् अनन्तरं यदि इकार आगच्छति पुनश्च इ एतयोः मेलनेन एकारस्य एव सृष्टिः भवति अतः समुचितविकल्पः अत्र राजा जुक्त इव राजेव इति एव शुद्धं जायते परवर्ती प्रश्नं पश्यन्तु प्रश्नः भवति एव सारङ्गेण अस्य प्रासङ्गिक अर्थं किम् एतदपि अनुच्छेदसन्दर्भात् वर्तते एतदपि अनुच्छेदसन्दर्भात् एव अस्ति अतः एतयोः विषये चर्चा न करणीया वर्तते यतोहि अनुच्छेदं दर्शनं विना एतस्याम् उत्तरं यदि कुर्मः चेत् कदाचित् अशुद्धं भवितुम् अर्हति अतः अद्यतन ये अंशः आसीत् तेषां विषये तु चर्चा अस्माकं सञ्जाता एव पुनः मिलामः मित्राणि आगामि सत्रे तावत्पर्यन्तं विरमामि जयतु भारतं वदतु संस्कृतं वन्दे मातरम् नमस्कार मित्राणि शुभसन्ध्या बहूनां तत्र एव आवेदनम् आसीत् निवेदनम् आसीत् यत् व्याकरणसम्पर्कीय किमपि वीडियो आनयन्तु इति